वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। अद्य नागेशोपाध्याय प्रणीत वैयाकरणसिद्धान्तलघुमञ्जूषाम् आश्रित्य यत् पञ्चदशं पत्रं प्रवृत्तं तत्र भुवः प्रभवः इति सूत्रार्थविचारः तथा ल्यब्लोपे कर्मण्यधिकरणे च इत्यादि वार्तिकचतुष्टयविचारः इत्येनम् अंशम् आश्रित्य मम पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, भुवः प्रभवः इति सूत्रस्य लघुव्याख्यानं, लघुमञ्जूषारीत्या सूत्रार्थविचारः, ततः ल्यब्लोपे कर्मण्यधिकरणे च इति वार्तिकविचारः, तदनन्तरं यतश्चाध्वकालनिर्माणं तत्र पञ्चमी, तद्युक्तादध्वनः प्रथमा सप्तम्यौ इत्यादि वार्तिकत्रयविचारः, तदनन्तरं पाठस्य सारः इत्येवम् अस्य पाठस्य मुख्याः अंशाः सन्ति। आदौ प्रस्तावनारूपेण किञ्चिदुच्यते। अतीते पाठे अपादानसंज्ञाविधायकम् आख्यातोपयोगे इति सूत्रं तथा जनिकर्तुः प्रकृतिः इति च सूत्रम् आश्रित्य लघुव्याख्यानं कृतं। तदनन्तरं तत्र लघुमञ्जूषारीत्या तस्य सूत्रद्वयस्य व्याख्यानं, ततः परं महाभाष्यरीत्या सूत्रप्रत्याख्यानप्रकारः इत्येवमाद्याः अंशाः अतीते पाठे विचारिताः सन्ति। सम्प्रति अद्यतनपाठसम्बद्धतया किञ्चिद् उपोद्घातरूपेण प्रोच्यते। आदौ भुवः प्रभवः इति सूत्रस्य लघुव्याख्यानं क्रियते। ततः परं ल्यब्लोपे कर्मण्यधिकरणे च इति वार्तिकस्य व्याख्यानं क्रियते। यथा प्रासादात् प्रेक्ष्यते इत्यादौ अस्य वार्तिकस्य प्रवृत्तिः। एवं यतश्चाध्वकालनिर्माणं तत्र पञ्चमी इति वार्तिकस्य, ततः परं तद्युक्तादध्वनः प्रथमा सप्तम्यौ इति वार्तिकस्य, तदनु कालात् सप्तमी च वक्तव्या इति वार्तिकस्य च विचारः क्रियते। अनया रीत्या अस्मिन् पाठे भुवः प्रभवः इति सूत्रार्थः विचार्यते। ततः परं ल्यब्लोपे कर्मण्यधिकरणे च यतश्चाध्वकालनिर्वाणं तत्र पञ्चमी, तद्युक्तादध्वनः प्रथमा सप्तम्यो, कालात् सप्तमी च वक्तव्या इत्येवं वार्तिकचतुष्टयस्य विचारः क्रियते। आदौ भुवः प्रभवः इति सूत्रस्य लघुव्याख्यानं क्रियते। अष्टाध्याय्यां प्रथमाध्यायस्य चतुर्थे पादे 31तममिदं सूत्रं भुवः प्रभवः इति। अपादानसंज्ञाविधायकेषु अष्टमं सूत्रमिदम्। अत्र कारके इति सूत्रमधिक्रियते। ध्रुवमपाये अपादानम् इति सूत्रात् अपादानम् इति च पदमनुवर्तते। एवं स्थिते भूसत्तायाम् इत्यस्मात् धातोः संपदादिभ्यः क्विब्वाच्यः इति वार्तिकेन क्विप् प्रत्ययः क्रियते। स च सर्वलोपी। नाम पकारस्य हलन्त्यमिति सूत्रे नित्संज्ञा, ककारस्य लशक्वदद्धिति इति सूत्रे नित्संज्ञा, इकारस्य उपदेशे अजननास्क सूत्रे नित्संज्ञा, तस्य लोपः इति त्रयाणाम् एतेषाम् इत्संज्ञकानां वर्णानां लोपः। ततः वकारमात्रमवशिष्टं
तस्य च वकारस्य वेरपृक्तस्य इति सूत्रेण लोपः भवति। अनया रीत्या यदा भू इति शब्दः क्विबन्तः जातः, क्विप् नाम कृत् प्रत्यय इति हेतोः कृत् तद्धित समासाश्च इत्येवं कृदन्तताम् आश्रित्य भू इत्यस्य प्रातिपदिकसंज्ञा भवति। तेन ततः सोजसमोट् इत्यादिना सूत्रेण षष्ठी विभक्ति एकवचने ङस् प्रत्यये कृते भू अस् इति दशायाम् अचिष्णु धातु भ्रमां योर् यौङ सूत्रेण ऊकारस्य स्थाने वङादेशे भुवस् भुव अस् भुवस् वृत्ते विसर्गे च भुवः इति भवति। अत्र भूः नाम किम् इत्युक्ते भवनम् इत्यर्थः। इदानीम् इतः पूर्वं जनिकर्तुः प्रकृतिः इति सूत्रं पठितं। तस्मात् सूत्रात् एकदेशस्य नाम जनिकर्तुः इति समासे केवलम् एकदेशस्य कर्तुः इत्यस्य अनुवृत्तिर्भवति, क्वचित् एकदेशोऽप्यनुवर्तते इति नियममाश्रित्य। तथा च भूकर्तुः नाम भुवः कर्तुः इत्यर्थः लभ्यते। द्वितीयं पदमस्ति प्रभवः इति। प्रभवन्ति अस्मात् इत्यर्थे अकर्तरि च कारकेयसंज्ञायाम् इत्यधिकारे रूदोरप् इति सूत्रेण अयम् ऊकारान्तः धातुस्य हेतोः अप् प्रत्यये कृते प्रभू अ सार्वधातुकार्धातुसूत्रेण ऊकारस्य गुणे ओकारे एचोयः सूत्रेण अवादेशे च प्रभवु अप्रभव सुप्रत्यये ऋतुसर्गे च प्रभवः। प्रभवः इत्युक्ते अस्मिन् सूत्रे केवलं प्रथमः प्रकाशः इत्यर्थः। तथा च भूकर्तुः प्रभवः इत्युक्ते प्रथमः प्रकाशः यः तत्कारकम् अपादानसंज्ञं भवति इति सूत्रार्थः लभ्यते। उदाहरणं भवति हिमवतो गंगा प्रभवति। नाम गंगायाः प्रथमप्रकाशः कुत्र इत्युक्ते हिमवत्पर्वते। एतत् हिमवत्पर्वते एव प्रथमम् उपलभ्यते गंगा। अत्र प्रश्नः आयाति प्रभवति इत्युक्ते प्रकाशते इत्यर्थः उक्तः। कथमयम् अर्थो लभ्यते? भूधातोः सत्ता इत्यर्थः किल इति चेत् धातूनाम् अनेकार्थत्वात् प्रकृतसूत्रे प्रभवः नाम प्रथमं प्रकाशः इत्यर्थः। क्वचित् उत्पत्त्यर्थकत्वमपि यथा धुन्धुस्तस्य सुतो भवत् इत्यत्र भूधातोः उत्पत्त्यर्थकत्वम् अस्ति। प्रकृते तु नाम प्रकृतसूत्रे तु भूधातोः उत्पत्तिः इति न अर्थः। कुतः इत्युक्ते न हि हिमवान् गंगायाः कारणम्। अत्र उत्पत्तिः इत्युक्ते हिमवत्पर्वते गंगानद्याः उत्पत्तिर्न जाता, किन्तु केवलं प्रथमप्रकाशः तत्र जातः। अतः न हि हिमवान् गंगायाः कारणं नाम गंगायाः उत्पत्तिस्थानं तन्नास्ति। स हि अन्येभ्यः कारणेभ्यः उत्पन्ना नाम विष्णुपादोद्भवा गंगा इत्येवं रीत्या नैकानि कारणानि तत्र उत्पत्तिकारणानि सन्ति इति हेतोः हिमवत्पर्वते नोत्पन्ना इति हेतोः अत्र उत्पत्त्यर्थकत्वं न स्वीक्रियते। अत्र तु केवलं प्रथमः प्रकाशः इति उपलभ्यते। अत एव जनिकर्तुः प्रकृतिः इत्यनेन नापादानता। यदि गंगानदी हिमवत्पर्वते उत्पन्ना स्यात् तर्हि ब्रह्मणः प्रजाः प्रजायन्ते इत्यत्रैव जनिकर्तुः प्रकृतिः इति सूत्रेणैव अपादानसंज्ञा वक्तुं शक्येत। अतः अत्र हिमवतो गंगा प्रभवति इत्यत्र गंगानद्याः उत्पत्तिस्थानं हिमवत्पर्वतः नास्ति इति लभ्यते। इदानीं लघुमञ्जूषारीत्या सूत्रार्थविचारः क्रियते। हिमवतो गंगा प्रभवति प्रथमप्रकाशोऽत्र धात्वर्थः तदाधारः हिमवान् अपादानकारणम्
हिमवदपादानकः गङ्गाकर्तृकः प्रथमः प्रकाशः इति बोधः। हिमवतः निस्सरमाणा गंगा प्रकाशते इति वा अर्थः इति नागेशोपाध्यायस्य पंक्तयः। सम्प्रति नागेशोपाध्यायपङ्क्तीनाम् अर्थः विवर्यते। तदाधारः इत्युक्तं नाम प्रथमप्रकाशस्य आधारः इत्यर्थः। हिमवदपादानकः गङ्गाकर्तृकः प्रथमः प्रकाशः इति। अन्ये सर्वेप्यंशाः अत्र ये अंशाः वक्तव्याः ते सर्वेपि लघुव्याख्यान एव विवृता इति हेतोः पुनः तेषाम् अंशानां विवरणमत्र न दीयते। एवं स्थिते एतावत्पर्यन्तं भुवः प्रभवः इति सूत्रं, सूत्रस्य अर्थः, उदाहरणं, भूशब्दस्य कः अर्थः, प्रभवः इति शब्दस्य कोऽर्थः, हिमवतो गंगा प्रभवति इत्यत्र जनकर्तुः प्रकृतसूत्रेण अपादानसंज्ञा कुतो न भवति इत्येवमाद्याः अंशाः विचारिताः सूत्रस्य प्रयोजनं प्रोक्तम्। एवं स्थिते महाभाष्ये इदं सूत्रं प्रत्याख्यातम्। तत्र महाभाष्ये पंक्तयः एवं सन्ति। अयमपि योगः शक्यो अवक्तुं कथं हिमवतो गंगा प्रभवति अपक्रामन्ति ताः तस्मादापः यद्यपक्रामन्ति नात्यन्तायापक्रामन्ति सन्ततत्वात् अथवा अन्याश्च प्रादुर्भवन्ति इति भगवतः पतञ्जलेः भाष्यकारस्य पंक्तयः एवं रीत्या सन्ति। सूत्रप्रत्याख्यान बोधिकाः इमाः पंक्तयः। सम्प्रति एतासां पंक्तीनाम् अर्थः विवरिष्यते। अत्र भाष्यकाराणाम् अयमाशयः अस्ति। प्र उपसर्गपूर्वक भूधातोः भवनपूर्वकं निस्सरणम् अर्थः। यथा वलाहकाद् विद्योतते विद्युत् इति स्थले इति अत्र किञ्चित् विचारणीयम्। पूर्वमस्माभिः अपादानसंज्ञा आरम्भे वलाहकाद् विद्योतते विद्युत् इत्युदाहरणं प्रोक्तम्। ततः पूर्वम् अपादानस्य त्रैविध्यमुक्तं। यथा निर्दिष्टविषयं किञ्चित् उपात्तविषयं तथा इत्येवं निर्दिष्टविषयम् अपादानम् एवं उपात्तविषयम् अपादानम् अनन्तरं प्रकारान्तरेणापि इति। सम्प्रति वलाहकाद् विद्योतते विद्युत्यत्र वि इत्युपसर्गपूर्वकद्युतदीप्तौ इति यो धातुर्वर्तते तस्य धातोः प्रकाशनमात्रन्नार्थः किन्तु निस्सरणपूर्वकद्युतिः अर्थः इति तत्र वर्णितं। तदेव उपात्तविषयम् अपादानम् इति। एवमेव प्रकृतेपि प्रभवति इत्युक्ते प्रा इत्युपसर्गपूर्वकभूधातोः केवलं प्रथमप्रकाशः इत्यर्थः न, किं तर्हि भवनपूर्वकं निस्सरणम् इत्यर्थः। तथा च यथा वलाहकाद् विद्योतते विद्युत् इत्यत्र उपात्तविषयम् अपादानमित्युक्तम् अत्रापि उपात्तविषयम् अपादानं हिमवतो गंगा प्रभवति इत्यत्र। तेन ध्रुवमपाये अपादानमिति सूत्रेणैव गंगायाः अपादानत्वं सिद्ध्यति। ततः अपादाने पंचमीति सूत्रेण पंचमी विभक्ति सिद्ध्यति इति हेतोः इदं सूत्रम् अनावश्यकमेव इति भाष्यकृत प्रत्याख्यातम्। एतावता ध्रुवमपायेऽपादानम् इति सूत्रादारभ्य भुवः प्रभवः इति सूत्रपर्यन्तम् अष्टौ अपादानसंज्ञासूत्राणि व्याख्यातानि। किन्तु प्रथमसूत्रेणैव नाम ध्रुवमपायेऽपादानमिति सूत्रेणैव इतरत्र सर्वत्रापि उदाहरणेषु अपादानसंज्ञा वक्तुं शक्यते वा इति हेतोः भीत्रार्थानां भयहेतुः इति सूत्रादारभ्य भुवः प्रभ इति प्रकृतसूत्रं यद्वर्तते तावत्पर्यन्तं सप्तापि सूत्राणि प्रत्याख्यातानि। न केवलं सप्तसूत्राण्येव
जुगुप्सा विराम प्रमादार्थानुपसंख्यानम् इति वार्तिकञ्च प्रत्याख्यातम्। एतावता पंचमी विभक्त्यर्थविचारे कश्चन प्रधानः प्रघट्टकः परिपूर्णः। सम्प्रति ल्यब्लोपे कर्मण्यधिकरणे च इति वार्तिकस्य लघुव्याख्यानं क्रियते। इदं वार्तिकं पंचमी विभक्तिविधायकम्। अत्र अपादानसंज्ञयः प्रसक्तिर्नास्ति, साक्षात् पंचमम् उपपद पंचमी विभक्तिः। इदानीं ल्यब्लोपे कर्मण्यधिकरणे च इति वार्तिकस्य एवं विवरणं दीयते। समानकर्तृकयोः पूर्वकाले इति सूत्रम्। तेन सूत्रेण कर्तृका या क्रिया तत्र क्रियाद्वयं भवति चेत् समानकर्तृके ये द्वे क्रिये तत्र धातोः क्त्वा प्रत्ययः भवति। तेन यदि धातोः पूर्वं कश्चन उपसर्गः अस्ति चेत् तदानीं समासेन पूर्वे क्त्वोल्यप् इति सूत्रेण क्त्वा प्रत्ययस्य स्थाने ल्यबादेशः भवति। यथा आगत्य पठति, अत्र आङ्गुपसर्गपूर्वक गमनधातोः कुगजप्राद इति सूत्रेण गद्यसमासे क्त्वा प्रत्यये ल्यबादेशे एवं आगमु य इति स्थिते मकारस्य अनुदात्तोपदेश इत्यादिना सूत्रेण लोपे ह्रस्वस्य पिति कुर्दितु इति सूत्रेण तुगागमे च आगत्य पठति। एवं स्थिते इदं वार्तिकं किं वदति इत्युक्ते ल्यब्लोपे नाम यत्र ल्यबन्तस्य प्रयोगः न श्रूयते किन्तु ल्यबन्तार्थः यत्र प्रतीयते तत्र कर्मणि अधिकरणे च पंचमी विभक्तिर्विधीयते। वस्तुतः कर्मणि द्वितीया वक्तव्या, अधिकरणे सप्तमी वक्तव्या, किन्तु कर्मणि प्राप्तां द्वितीयाम् अधिकरणे प्राप्तां सप्तमीं च बाधित्वा अनेन वार्तिकेन पंचविभक्तिर्भवति। अत्र आदौ कश्चन दृष्टान्तः दीयते। कुतो भवान् इति प्रश्नः। समाधानं किमुच्यते? पाटलिपुत्रात् इति। वस्तुतः कुतो भवान् आगतः इत्येवमरीत्या आगमनक्रिया बोधकः शब्दः प्रयोक्तव्यः। पाटलिपुत्रात् आगतोऽस्मीति आगमनक्रियाबोधकशब्दः प्रयोक्तव्यः, किन्तु तदभावेपि गम्यमानक्रियामादाय अर्थात् अध्याहतक्रियामादाय तत्र अपादानसंज्ञा भवति, पंचमीविभक्तिश्च भवति इति तत्र उक्तम्। एवमेव प्रासादात् प्रेक्ष्यते इत्यत्र प्रासादम् अधिरुह्य प्रेक्ष्यते इति नाम प्रासादम् अधिरुह्य प्रेक्ष्यते इति वाक्ये ल्यबन्तस्य प्रयोगः अस्ति। प्रासादात् प्रेक्ष्यते इत्युक्ते स एव अर्थः, अर्थे नास्ति ईषदपि भेदः। किन्तु प्रासादम् अधिरुह्य प्रेक्ष्यते इत्यत्र ल्यबन्तशब्दः श्रूयते, प्रासादात् प्रेक्ष्यते इत्यत्र ल्यबन्तस्य श्रवण अभावेपि तदर्थः प्रतीयते इति हेतोः अत्र वस्तुतः प्रासादम् इति कर्मणि द्वितीया वक्तव्या, किन्तु तद्बाधनेन अनेन वार्तिकेन पंचविभक्तिर्विधीयते। प्रासादात् प्रेक्ष्यते अत एव कर्मणि द्वितीया। कुत्र? प्रासादमधिरुह्य प्रेक्ष्यते नाम यत्र ल्यबन्तशब्दः श्रूयते चेत् कर्मणि द्वितीया। ल्यबन्तशब्दः न श्रूयते किन्तु तदर्थः प्रतीयते चेत् तत्र तु पंचमी। एवमेव आसनात् प्रेक्ष्यते द्वितीयम् उदाहरणं। नाम आसने उपविश्य प्रेक्ष्यते। पश्यन्तु, आसने उपविश्य प्रेक्ष्यते इत्यत्र उपविश्य ल्यबन्तस्य प्रयोगः अस्ति, अतः तत्र इदं वार्तिकं न प्रवर्तते। तेन तत्र अधिकरणे सप्तमी भवति आसने उपविश्य प्रेक्ष्यते इति। किन्तु तस्मिन्नेव अर्थे नाम आसने उपविश्य प्रेक्ष्यते इत्यस्मिन्नेव अर्थे आसनात् प्रेक्ष्यते इति प्रयोगः यत्र अस्ति तत्र ल्यबन्तार्थः प्रतीयते, किन्तु ल्यबन्तशब्दस्य प्रयोगः नास्ति इति हेतोः ल्यब्लोपे कर्मण्यधिकरणे च इति वार्तिकेन अत्र अधिकरणे अर्थे पंचविभक्तिर्भवति इति सामान्यतः अस्य व्याख्यानम्। लघुमञ्जूषारीत्या इदानीं वार्तिकार्थं पश्यामः। प्रासादात् प्रेक्ष्यते इत्यादौ
वाक्यैकदेशन्यायेन बोधः। पंचम्यर्थः ल्यबन्तार्थक्रिया कर्म आसनात् प्रेक्षते इत्यादौ उपविश्य इत्याद्यर्थात् अधिकरणं पंचम्यर्थः। प्रासादादितः निस्सरता चक्षुषा तद्वृत्त्या वा प्रेक्षते इत्यर्थः। प्रासादस्य पुरुषान् निष्क्रमणमेव प्रासादावधिकत्वेन उपचर्यते इति भाष्यमतम् इति। सम्प्रति नागेशोपाध्यायस्य आशयः निरूप्यते। प्रासादकर्मक पूर्वकालावच्छिन्न आरोहणकर्तृकर्तृकं तदव्यवहितोत्तरकालिकं प्रेक्षणम् इति बोधः। कुत्र? प्रासादात् प्रेक्षते इत्यत्र। तेन तत्समुदायस्य समुदाये अर्थे शक्तिः वार्तिकबलात्। अत्र वाक्यैकदेशन्यायेन इत्युक्तं। प्रविशपिण्डीम् इति सम्पूर्णे वाक्ये प्रयोक्तव्ये प्रविश इत्यनेनापि प्रकरणादर्थः लभ्यते, पिण्डीम् इत्यनेन वा अर्थः लभ्यते इति हेतोः सम्पूर्णे वाक्ये प्रयोक्तव्ये वाक्यस्य एकदेशः यत्र प्रयुज्यते तेनापि बोधः सिद्ध्यत्येव। तद्रीत्या अत्रापि प्रासादम् अधुर्ह्य प्रेक्षते इति सम्पूर्णे वाक्ये प्रयोक्तव्ये प्रासादात् प्रेक्षते इत्यस्यापि वाक्यस्य प्रयोगे कथं बोधः इत्युक्ते वाक्यैकदेशन्यायेन। अत्र ल्यब् लोपे इत्युक्तं वार्तिकृतं। तेन ल्यबन्धस्य प्रयोगे तु इयं पंचमी न पूर्वमुक्तम्। अतएव प्रासादम् अधुर्ह्य प्रेक्षते तत्र कर्मणि द्वितीया एव भवति ल्यबन्धस्य प्रयोगस्य सत्वे, न तु प्रकृतवार्तिकेन पंचमी। प्रेक्षणम् इति वर्तते। प्रेक्षणं नाम चक्षुषा पदार्थानां ज्ञानं प्रा उपसर्गपूर्वक ईक्षदर्शने इति धातुः। नाम चक्षुषा पदार्थानां ज्ञानं। तैजसं चक्षुः बहिः निःसृत्य पदार्थान् गृह्णाति। अंगभूतनिस्सरणं प्रति प्रासादः उपात्तविषयम् अपादानम्। अनेन किं ज्ञायते? इदमपि वार्तिकं भाष्ये प्रत्याख्यातं। यत्र निसृत्य इत्यर्थः प्रायेण यत्र श्रूयते एवं प्रकृतस्थले तत्र उपात्तविषयम् अपादानमिति। एतावता अंगभूतनिस्सरणं प्रति प्रासादः उपात्तविषयम् अपादानमिति हेतोः प्रासादात् प्रेक्षते इत्युक्ते प्रासादः उपात्तविषयम् अपादानं भवति। तेन ध्रुवोपायेपादानमिति सूत्रेणैव अत्र अपादानत्वं सिद्ध्यति। अतः अपादाने पंचमी इति सूत्रेणैव पंचमीविभक्तिः अस्य वार्तिकस्य आवश्यकता नास्ति इत्यर्थः। चैत्रः प्रासादादिप्रदेशात् चाक्षुषं तेजः प्रसार्य पदार्थान् गृह्णाति इत्येवं रीत्यर्थः वक्तव्यः। अतः अपादाने एषा पंचमी साधयितुं शक्येत हेतोः इदं वार्तिकं नावश्यकम् इति भाष्यकाराणाम् आशयः। सम्प्रति यतश्चाध्वकालनिर्माणं तत्र पंचमी इति वार्तिकस्य लघुव्याख्यानं क्रियते। यतः इति वर्तते नाम यदवधित्वेन आश्रित्य अध्वनः कालस्य वा निर्माणं। क्वचित् पाठान्तरं वर्तते निमानम् इत्यपि। उभयमपि अस्माभिः स्वीक्रियते। तथा च यदवधित्वेन आश्रित्य अध्वनः कालस्य वा निर्माणम् अथवा निमानं प्रतिपाद्यते तद्वाचकात् प्रातिपदिकात् पंचमी विभक्तिर्भवति इति अस्य वार्तिकस्य अर्थः। उदाहरणं वनात् ग्रामः योजनं योजनेवा इति वाक्यम्। अत्र यदवधित्वेन आश्रित्य अध्वनः निर्माणं प्रतिपाद्यते इत्युक्ते वनम् अवधित्वेन आश्रित्य अध्वनः निर्माणं प्रतिपाद्यते इति हेतोः तद्वाचकात् इत्युक्ते वनवाचकात् वन इति प्रातिपदिकात् पंचविभक्तिर्भवति। तेन वनात् इति अत्र पंचमी। एवमेव कार्तिक्या आग्रहायणी मासे अत्रापि एवं यदवधित्वेन आश्रित्य कालस्य निर्माणम् अथवा निमानं प्रतिपाद्यते इत्युक्ते कार्तिकी रूपः यः कालः तदवधित्वेन आश्रित्य कालस्य
निमानङ्करीति हेतोः कार्तिकी इति कालवाचकात् प्रातिपदिकात् प्रकृतवार्तिकेन पञ्चविभक्तिर्विधीयते। एतावत् किं जातं, यत्र अध्ववाचकं प्रातिपदिकं कालवाचकं वा प्रातिपदिकं तत्र अध्वनः निर्माणम् अथवा कालस्य निर्माणं निमानं वा प्रतिपाद्यते चेत् तादृश अध्ववाचकात् अथवा तादृश कालवाचकात् प्रातिपदिकात् पञ्चविभक्तिः भविष्यति इति अस्य वार्तिकस्य अर्थः। द्वितीयं वार्तिकं भवति तद्युक्ता तद्ध्वनः इति वार्तिकं, तस्य लघुव्याख्यानम्। अत्र द्वितीयं वार्तिकं नाम वस्तुतः एतत् त्रितयस्य मिलित्वा एकेनैव वार्तिकत्वेन व्यवहारोऽपि कश्चित् वर्तते। अतः एतत् त्रितयदृष्ट्या इदं द्वितीयं तावदेव। तद्युक्ता तद्ध्वनः प्रथमा सप्तम्यौ इति। अध्ववाचकप्रयुक्तपञ्चम्यर्थेन अर्थद्वारा युक्तात् निर्मीयमाण अध्ववाचिनः प्रथमा सप्तमी च प्रवर्तते इति वार्तिकार्थः। सम्प्रति वनाद् ग्रामः योजनं योजनेवा इति उदाहरणम्। अत्र पश्यन्तु, अध्ववाचकयुक्त पञ्चम्यन्तं पदम् इत्युक्ते वनात् इति नाम पूर्ववार्तिकेन अत्र पञ्चमी। तेन अर्थद्वारा युक्तात् निर्मीयमाण अध्ववाचनः इत्युक्ते योजन इति शब्दः। तस्मात् तत्र प्रथमा सप्तमी इति विभक्तिद्वयं प्रवर्तते। तेन योजनं प्रथमविभक्तौ, योजने इति सप्तमीविभक्तौ, तथा च वनात् ग्रामः योजनं योजनेव इति रूपं सिद्ध्यति। तादृशपञ्चम्यन्तात् निर्मीयमाणवाचकात् योजनशब्दात् प्रथमा तथा सप्तमी इति लभ्यते। एवम् अत्र त्रिषु तृतीयं वार्तिकं भवति यथा कालात् सप्तमी च वाच्या इति। तद्युक्तात् इत्यनुवर्तते। तद्युक्तात् तद्ध्वनः इति वार्तिका तद्युक्त कालवाचक पञ्चम्यन्तात् इत्यर्थः। कार्तिक्या आग्रहायणी मासे इति। अत्र यतश्चाध्वकालनिमानम् इति वार्तिकेन कार्तिकी इति प्रातिपदिकात् पञ्चमी जाता। तादृशकालवाचकपञ्चम्यन्तेन युक्तः कालवाचकः इत्युक्ते मासः। तादृशमासशब्दात् अनेन वार्तिकेन सप्तमीविभक्तिर्विधीयते। अयं प्रयोगः सिद्ध्यति, कार्तिक्या आग्रहायणी मासे इति। अत्र आग्रहायणी इत्यत्र अग्रे हायनं यस्याः सा इत्यर्थे बहुव्रीहि समासः। अग्रहायन प्रज्ञादिभ्यश्च इति सूत्रेण अण् प्रत्ययः भवति, नाम अग्रहायनमेव आग्रहायनम् इति। तेन अण् प्रत्यये आदिवृद्धौ आग्रहायण, ततः पूर्वपदार्थसंज्ञासूत्रेण णत्वम् आग्रहायण। स्त्रीत्वविवक्षायाम् अण्णन्तत्वात् टिड्ढाणिकसूत्रेण ङि प्रत्यये कृते आग्रहायणी इति। इदानीम् एतानि त्रीण्यपि वार्तिकानि परस्परं सम्बद्धानि। नाम आद्येन वार्तिकेन यदा पञ्चमविभक्तिर्भवति तदनन्तरं तत्र प्रथमा सप्तम्यो भवतः द्वितीयवार्तिकेन उक्तं। तत्र पुनः प्रथमं वार्तिकमेव आश्रित्य तृतीयेन वार्तिकेन सप्तमीविभक्तिर्विधीयते इति। अनया रीत्या त्रीण्यपि वार्तिकानि अत्र परस्परं सम्बद्धानि। सम्प्रति लघुमञ्जूषारीत्या एतद्वार्तिकतृतीयस्य विचारः क्रियते। वनात् ग्रामो योजनं योजनेव। अत्र अव्यवहितोत्तरत्वं पञ्चम्यर्थः, स्वाव्यवहितोत्तरवृत्तित्वं प्रथमा सप्तम्योरर्थः। एवञ्च वन अव्यवहितोत्तर योजन अव्यवहितोत्तर देशवृत्तिः ग्रामः इति बोधः भवति। एवमेव कार्तिक्या आग्रहायणी मासे कालवाचके तत्र स्वावयवकत्वं पञ्चम्यर्थः, स्व अव्यवहितोत्तरकालवृत्तित्वं सप्तम्यर्थः। तथा च कार्तिक्यवयवक त्रिंशत्तिथ्यात्मक मास अव्यवहितोत्तरवृत्तिः आग्रहायणी इत्यर्थः इति। इदानीं मञ्जूषाकाराणां पङ्क्तीनाम् आशयः विवरिष्यते। अयं नागेशग्रन्थः खण्डदेव निराकरणाय प्रवृत्तः। अत्र
అవధిత్వం పంచమ్యర్థః వనావధిక యోజన పరిమిత దేశవృత్తి గ్రామః इति फलितः प्रथमार्थः अधिकरणत्वमेव इति खण्डदेवस्य ग्रन्थः नाम भाट्टरहस्ये प्रकृतवार्तिकस्य व्याख्याने महात्मना खण्डदेवे एवं रीत्या प्रोक्तं किमिति अत्र अवधित्वं पंचम्यर्थः वनावधिक योजन परिमित देशवृत्तिर्ग्रामः नाम वनात् योजनं योजनेव ग्रामः इत्यत्र उक्तं प्रथमार्थः अधिकरणत्वमेव इति इदानीम् अत्र पङ्क्तिद्वये अस्माकं दृष्टिः भवेत् कथम् इत्युक्ते वनात् इत्यत्र या पञ्चमीविभक्तिः श्रूयते प्रकृतवाक्ये तस्याः पञ्चम्याः वधित्वमर्थः इति ग्रामः इत्यत्र यः प्रथमाविभक्त्यन्तशब्दः श्रूयते अधिकरणत्वम् इत्यर्थः इति नागेशसिद्धान्ते तु पञ्चम्यर्थः कः कुत्र वनात् इत्यत्र इत्युक्ते अव्यवहितोत्तरत्वं पञ्चम्यर्थः स्पष्टमुक्तम् अतः अव्यवहितोत्तरत्वं पञ्चम्यर्थः इति कथयितुः नागेशस्य मते खण्डदेव निराकरणम् इति वर्तते प्रथमाविभक्त्यर्थः कः इत्युक्ते अव्यवहितोत्तरदेशवर्तित्वम् एतावता पुनः पुनः जागृते पश्यामः खण्डदेव सिद्धान्ते वनात् इत्यत्र पञ्चम्यर्थ अवधित्वं नागेषु सिद्धान्ते पञ्चम्यर्थः अव्यवहितोत्तरत्वं ततः खण्डदेव सिद्धान्ते प्रथमभक्त्यर्थ अधिकरणत्वं नागेषु सिद्धान्ते तु अव्यवहितोत्तरदेशवर्तित्वम् इति स्पष्टं भेदः प्रतीयते तथा च वैयाकरणसिद्धान्तानुसारेण वनात् ग्रामः योजनं योजने वा इत्यत्र एवं शब्दबोधः वनावधिकाव्यवहितोत्तर योजन अव्यवहितोत्तरदेशवर्तिर्ग्रामः एवं स्थिते कालस्य उदाहरणं दत्तं कार्तिक्य आग्रहायणी मासे इति कार्तिकी नाम कार्तिकमासे या पूर्णिमा सा कार्तिकी एवं आग्रहायणी इत्युक्ते मार्गशीर्षमासे या पूर्णिमा तस्याः आग्रहायणी इति द्वयोः मध्ये नाम कार्तिकी आग्रहायणी इत्यनयोर्मध्ये नास्ति मासात्मकः कालः किन्तु 29 दिनानि मासः नाम किं 30 दिनानि भवन्ति चेत् मासः अस्य उद्देशं किम् इत्युक्ते नाम कार्तिकीम् आरभ्य आग्रहायणी मास त्यक्त्वा आदौ गणना क्रियते चेत् नाम मर्यादायाम् अर्थे 29 दिनानि भवन्ति तत्र मासत्वोपपत्तये स्व अव्यवहितोत्तरकालवृत्तित्वं सप्तम्यर्थः अतः 31 दिनान्येव सन्ति इति केषाञ्चिन् मतन्तः न किन्तु अत्र मासः नाम 30 दिनानि सन्ति कथं स्व अव्यवहितोत्तरकालवृत्तित्वं सप्तम्यर्थः इति कथनेन इदानीं समन्वयः क्रियते स्वं नाम कार्तिकी तदवयवक 30 दिनात्मक मास अव्यवहितोत्तरकालवृत्तिः आग्रहायणी इति अत्र बोधः भवति एवं स्थिते वार्तिकानि सर्वाणि इमानि प्रत्याख्यातानि वनान्निसृत्य योजने गते ग्रामः इत्यत्र प्राप्यते इत्यध्याहारेण बोधः निसृत्य इति परावरयोगे च इति क्त्वा वनावधिक विभागानुकूल व्यापार संबद्धे योजने गते ग्रामः प्राप्यः इति बोधः योजनम् इत्यस्य प्रथमान्तत्वे गतं चेत् इति शेषः कार्तिक्या इत्यादेरपि ततः प्रभृति गते मासे आग्रहायणी इत्यर्थ इति भाष्यमतं यत्र कुत्रापि इति भाष्यमतम् इत्यायाति चेत् तस्य सूत्रस्य अथवा वार्तिकस्य प्रत्याख्यानं जातमित्येव मन्तव्यम् इदानीं भाष्याशयः भाष्ये इदमत्र प्रयोक्तव्यं सत् न प्रयुज्यते गवीधुमतो निसृत्य साङ्काश्यं 4 योजनानि इति पङ्क्तिः पंक्तिं पुनः पश्यामः
इदम् अत्र प्रयोक्तव्यं सत् न प्रयुज्यते गवीधुमतः निसृत्य साङ्काश्यं चत्वारि योजनानि इति वाक्यम्। अत्र गवीधुमत् नाम कश्चन नगरविशेषः, एकस्य नगरस्य नाम। ततः निसृत्य नाम तस्मात् नगरात् निसृत्य चत्वारि योजनानि गतानि चेत् साङ्काश्च नगरं प्राप्यते इत्यर्थः। अत्र निस्सरणक्रियामादाय गवीधुमतः अपादानत्वं पूर्वोक्तैव रीतिः। एतावत् निस्सरणक्रियामादाय गवीधुमत् इत्यस्य नगरस्य अपादानत्वं। तेन किं भवति नाम ध्रुवोपायपादनसूत्रेण अपादानम् उपात्तेषु अपादानं तेन अपादाने पंचमी इति सूत्रेणैव पंचमी सिद्ध्यति इदं वार्तिकं नावश्यकम्। योजने इत्यत्र गते इत्यध्याहारः क्रियते तेन योजने गते सति इत्येवं यस्य च भावेन भावलक्षणमिति सूत्रेण सत्सप्तमी। ततः साङ्काश्य इति शब्दात् प्रातिपदिकार्थे प्रथम। एतावत् किं जातम् अत्र या या विभक्तिः प्रवर्तयितुमिष्टा सा सर्वापि प्रकारान्तरेणैव सिद्धा इति हेतोः इदं वार्तिकं प्रत्याख्यातं भगवता पतञ्जलिना। वना निसृत्या इत्यत्र परावरयोगे च निसृत्य परावरयोगे च इति सूत्रेण क्त्वा प्रत्ययः। नाम परेण पूर्वस्य अवरेण परस्य योगे गम्ये धातोः क्त्वा प्रत्ययः भवति इत्यर्थसूत्रार्थः। यथा अप्राप्य नदीं पर्वतः नाम दाक्षिणात्यानां गंगाम् अप्राप्य विन्ध्यपर्वतः अस्ति। गंगाप्राप्ति विरह विशिष्टदेशस्थः विन्ध्यः। विन्ध्यात् परा गंगा इति गम्यते। पर्णदीयागः अत्र विन्ध्यपर्वतस्य अस्ति। एवम् अतिक्रम्य पर्वतं स्थिता नदी नाम गंगायाः पूर्वः विन्ध्यः इत्यर्थः। अवरपर्वतयोगः अत्र वर्तते तद्वत् प्रकृतेऽपि। एतावत् वनावधिकविभागानुकूलव्यापारसम्बद्धे योजने गते ग्रामः प्राप्यः इति बोधः। अत्र भाष्ये इदमत्र प्रयोक्तव्यं सत् न प्रयुज्यते कार्तिक्या प्रभृत्याग्रहायणी इत्युक्तम्। अनया रीत्या वार्तिकत्रयप्रयोजनस्य अन्यथा सिद्धत्वात् इदं वार्तिकत्रयं पूर्वं लब्लोपे कर्मणि इति वार्तिकस्य प्रत्याख्यानं कृतमेव। सर्वेषां वार्तिकानां प्रत्याख्यानं भाष्ये कृतं दृश्यते। अनया रीत्या अस्मिन् पाठे भवः प्रभवः इति सूत्रस्य व्याख्यानं तत्प्रत्याख्यानप्रकारः ततः परं ल्यब्लोपे कर्मण्यधिकरणे च यतश्चाध्वकालनिर्माणं तत्र पंचमी तद्युक्तादध्वनः प्रथमा सप्तम्यौ काला सप्तमी च वाच्या इति वार्तिकचतुष्टयस्य व्याख्यानं। महाभाष्यरीत्या एतेषां सर्वेषां प्रत्याख्यानं च नाम अत्र सर्वत्रापि ध्रुवोपायेपादमिति सूत्रेणैव प्रायः उपात्तविषयम् अपादानं समाश्रित्य अत्र अपादाने पंचमी इति वार्तिकेन पंचमविभक्तिः साधयितुं शक्यते इति हेतोः इमानि सर्वाण्यपि वार्तिकानि प्रत्याख्यातानि इत्येवमाद्याः अंशाः विस्तरेण अस्मिन् पाठे विचारिताः इति शम्।